उपाधिक्षद्दास्यं तव चरणनाम गुरुरसौ मरालानां शङ्खे शरणौ अतस्ते निस्तन्द्रं नियतममुना सख्यपदवीं प्रसन्नं पादोजं प्रति ददति कामाक्षी कुतुकम् दधानैः संसर्गं प्रकृतिमलिनैः षट्पदकुलैः द्विजाधीशा श्लाघाविधिषु विदधिभिर्नुकुलतां रजो मिश्रैः पद्मैर्नियतमपि कामाक्षीपदयोः विरोधस्ते युक्ते विषमसरवैरिप्रियतमे कवित्वश्रीमिश्रीकरणनिपुणौ रक्षणचणौ विपन्नानां श्रीमन्नलिनमुसृणौ सोणकिरणौ मुनीन्द्राणामन्तःकरणशरणौ मन्दसरणौ मनोग्नौ कामाक्ष दुरितहरणौ नौमि चरणौ परस्मात् अदपि च परयोर्मुक्तिकरयोः नकश्रीभिज्योत्स्नाकलिततुलयोस्त्रामतलयोः लिलीये कामाक्ष निगमनुतमोर्नाकिनतयोः निरस्ताप्रोन्नीलन्नलिनमदयोरेव पदयोः स्वभावाधन्योन्यं किसलयमपीदं तव पदम् मद्रिं न सोणिं न भगवति दधाते सदृशतां वने पूर्वस्येच्छ सततमवने किं तु जगतां परस्ये स्थं भेधः स्फुरति हृदि कामाक्षि सुधियाम् कथं वाचलोऽपि प्रकटमणिमञ्जीरनिनदैः सदैवानन्द्राद्रान् विरचयति वाचं यमजनान् प्रकृत्या चे श्रोणच्छविरपि च कामाक्षी चरणो मनीषा नैर्मल्यं कथमवनुणान् मां सलयते चलतृष्टावीचीपरिचलनपर्याकुलतया मुहुर्भ्रान्तस्तान्तः परमशिव वामाक्षी परवान् पितृषः कामाक्षी प्रचुरतरकर्मां बुधिममुं कदाहं लप्स्यते चरणमणिसेतुं गिरिसुते विशुष्यन्त्यां प्रभसरितदुरितग्रीष्मसमयप्रभावेण क्षीणे सति मम मनः के च त्वदीयः कामाक्षी स्फुरितचरणाम्भो दमहिमा नभो मा सा टोपं न गपति सुते किं न कुरुते विनम्राणां चेतो भवनवलभे सीम्निचरणप्रदीपे प्रकाश्यं दधति तव निर्धूततमसी असीमा कामाक्षी स्वयमलघतुष्कर्मलहरी विघर्नन्ति शान्तिं शलभपरिपाटीव भजते विराजन्ति सुक्तिर्नखकिरणमुक्तामणिततेः विपत्पाथोरासौ तरिरपि नराणां प्रणमतां त्वदीयः कामाक्षी ध्रुवमलकवह्निर्भवने मुनीनां ज्ञानाग्नेर्निरयमङ्घीर्विजयते